हि नत्वा सरस्वतीं देवीं शुद्धां गुण्यां शुद्धां पुण्यां करोम्यहम् पाणिनीय प्रवेश पाणिनी प्रविष्टाय बहुसिद्धान्त प्रभुसिद्धकौमुदीम्। ओम प्रत्ययानाम् अभ्यासः अस्माभिः क्रियते। कृदन्त प्रत्ययेषु अस्माभिः तुमुन् त्वा ल्यप् तक् तवतु तव्यत् अणियर् यत् शत्रुशानच् एते ल्युट् प्रत्ययाः दृष्टाः। गतकक्षायाम् अस्माभिः ण्वुल् प्रत्ययः दृष्टः। अधुना पुनः कृदन्तेषु बहवः प्रत्ययाः भवन्ति, तेषु ये ये अवशिष्टाः तेषां विचारः संक्षेपेण करिष्यामः। स्लाइड् शेर्। ल्युट् प्रत्ययः गतकक्षायां दृष्टः, न तु ण्वुल् प्रत्ययः। ल्युट् प्रत्ययस्य भाववाचकं रूपं भूत्वा पठनं, स्मरणं, मार्जनम् इत्यादिकं रूपं साध्यते क्रियापदेन। अद्य ण्वुल् प्रत्ययविषये किञ्चित् पठिष्यामः। ण्वुल् इति कश्चन प्रत्ययविशेषः। तत् ण्वुल् इत्यस्य नकारस्य इत्संज्ञा भवति, लकारस्य इत्संज्ञा भवति, वका उ इति अवशिष्यते। तस्य उ इत्यस्य स्थाने अक इति आदेशः भवति। तस्य कृते सूत्रद्वयमस्ति, णुल् पृचौ। अनेन सूत्रेण णुल् प्रत्ययः तथा कृच् प्रत्ययः क्रियते। कस्मात् क्रियते इति चेत् धातोः णुल् प्रत्ययः अपि भवति, धातोः मेन् रूटतः कृच् प्रत्ययः अपि भवति। अद्य प्राथम्येन वयं णुल् प्रत्ययविषये फोकस् कुर्मः। अनन्तरं कृच् प्रत्ययस्य अपि रूपाणि कथं भविष्यन्ति तदहं प्रतिपादयामि। धातोः नाम मूलरूपतः णुल् प्रत्ययः भवति। कस्मिन् अर्थे भवति इति चेत् कर्तरि अर्थे अयं प्रत्ययः भवति, कर्त्रार्थे इति उक्तम्। तस्य उपयोगः कथं कर्तव्यः इति चेत् अस्माभिः एकदा तुमुन् प्रत्ययविषये किञ्चित् दृष्टमासीत्। क्रियार्थायां क्रियायाम् उपपदे भविष्यति अर्थे धातोः एतो प्रत्ययौ स्तः। तुमुन् प्रत्यये यथा भवति तथैव णुल् प्रत्ययस्य अपि अर्थः करणीयः भवति। उदाहरणेन ते ज्ञास्यते एव। एकं धातुं स्वीकृत्य णुल् प्रत्ययं कृत्वा अहं रूपं प्रदर्शयामि। डुक्रुञ् करणे इति रूपं कदाचित् श्रुतं स्यात्। नहि नहि रक्षति डुक्रुञ् करणे। डुक्रि दुकुन्तले धातुः वर्तते। मेन् तत्र रूट् किं वर्तते इति चेत् डुक्रुञ्। तत्र केवलं कृ इति अवशिष्यते। डु इत्यस्य आदिरि तुडव इत्यनेन संज्ञा भवति, तस्य लोपः इत्यनेन डु गच्छति। ञ इति हलन्तं सूत्रेण तस्यापि संज्ञा। डु प्लस ञ इत्यस्य लोपो भूत्वा केवलं कृ अवशिष्यते अत्र। चेत् कृ इति धातोः अयं णुल् प्रत्ययः आनीयते। कृ अयं धातु वर्तते, तस्मात् धातोः णुल् इति प्रत्ययः आनीयते। णुल् प्रत्ययस्य अपि लकारस्य इत् संज्ञा भवति बाय हलन्त्यं। नकारस्य अपि इत् संज्ञा भवति बाय आदिरि तुडवः। तु तवर्गे विद्यमानः नकारः अस्ति इति कृत्वा तस्य नकारस्य इत् संज्ञा भवति। किम् अवशिष्यते? केवल वु इति अवशिष्यते। केवल कृ प्लस उ इति अवशिष्यते। चुटु इति एकं सूत्रं, चुटु प्रत्ययान्तौ न, चुटु इत्यनेन न, आदिरि तुडव इत्यनेन भवति। अस्तु, अधुना लिखितं चेत् अत्र आदिरि तुडवः इत्यनेन इत्संज्ञा कर्तव्या। कृ प्लस उ इति अवशिष्यते। अधुना एकं सूत्रं पुनः कृदन्तप्रकरणे गच्छति। योरणाकौ इति एकं प्रसिद्धं सूत्रं वर्तते, बहुवारम् आयाति इदं सूत्रं कृदन्तप्रकरणेषु। तस्य अर्थः कः उच्यते? यु तथा उ
एतयोः स्थाने क्रमेण अन् तथा अक् अक इति आदेशः भवति। नाम किम्? यदि तत्र यु इति अस्ति कस्यचित् प्रत्ययस्य अवशिष्टं रूपं, तस्य स्थाने अन इति आदेशः भवति। यथा अस्माभिः कुत्र साधितं? कः प्रत्ययः पठितः गतकक्षायां? ल्युट् प्रत्यय। ल्यूट् ल्यूट् ल्युट् इत्यत्र यु इति अवशिष्टः आसीत्। तत्र युवोरणाको अनेन सूत्रेण अन प्रत्ययः कृतः आसीत्। तेन पठनं गमनम् इत्यादिकं रूपम् अस्माभिः साधितं। किन्तु अद्य अयं ऊल् प्रत्ययः पठ्यते। ऊल् प्रत्ययस्य उ अवशिष्यते। तस्य उ इत्यस्य स्थाने अक इति आदेशः भवति। अधुना स्थितिः का आसीत्? कृ प्लस् उ इति स्थितिः आसीत्। अधुना उ इत्यस्य स्थाने अक इति आदेशः भवति। कृ प्लस् अक इति स्थितिः वर्तते। तेन किं? तेन अयम् अक प्रत्यय तस्य पुनः निद्वद्भावः अस्ति। निद्भावः निद्भावः नाम किं? नकारस्य इत् संज्ञा आसीत्। मूर्धन्य नकारः अत्र आसीत् खलु। अत्र नकारस्य इत् संज्ञा आसीत्। नित् संज्ञायाः फलं किं भवति? अचोणे इति इदमेकं सूत्रं वर्तते। तत् सूत्रं किं वदति? यदि नित् प्रत्ययान्तं अग्रे वर्तते चेत् अच् इत्यस्य वृद्धिर्भवति। चेत् कृ इत्यत्र ऋकारः आसीत्। तस्य ऋकारस्य वृद्धिं कुर्मश्चेत् कार् इति रूपं भवति। कार् इति अभूत्। ततः अक अकारः रकारमध्ये गच्छति। कारक इति रूपम् इति प्रातिपदिकम् अस्माभिः अनेन कृदन्त प्रत्ययेन नील् प्रत्ययेन तथा नील् इत्यस्य स्थाने अक प्रत्ययेन कारक इति रूपं लब्धम्। अधुना तत्र यदि पुल्लिङ्गरूपं साधनीयं चेत् रामवत् प्रक्रिया भवति। स्त्रीलिङ्गे रमावत् तथा नपुंसकलिङ्गे वनंवत्। पुल्लिङ्गे रूपं भविष्यति कारकः कारकौ कारकाः। स्त्रीलिङ्गे रूपं भविष्यति कारिका कारिके कारिकाः। नपुंसकलिङ्गे कारके कारकाः। एवं सर्वं प्रचलति। उदाहरणं किं? कार्यस्य कर्ता। एषः कार्यस्य कर्ता अस्ति। कार्यस्य कर्ता गच्छति, द डूअर। ये त्रिच प्रत्ययंत यहाँ हमें प्रसिद्ध रूप है। कैसे होता है हम अगली स्लाइड में देखने वाले हैं। लेकिन इसका जो भी अर्थ होता है ना, वही अर्थ कारक इस शब्द का भी होता है। जैसे कि कार्यस्य कारकः याति गच्छति। नाम किम? द परफॉर्मर ऑफ एक्शन इज गोइंग। कारकेन कार्यं कृतं। द वर्क इज डन बाय कारक इन द सेंस बाय डूअर। कारक मीन्स डूअर, याचक मीन्स बेगर, नायक मीन्स लीडर, लेखक मीन्स राइटर, सेवक सर्वंट सर्वर, दर्शक वन हु सीज, पूजक वर्शिपर, धावक रनर, वाहक वन हु कैरीज कैरियर, चिंतक थिंकर, गणक काउंटर, पालक प्रोटेक्टर, पाठक टीचर, अध्यापक अगेन टीचर। सो तस्य उपयोगः कर्तुं शक्यते। कार्यस्य कर्ता, धनस्य याचकः, राष्ट्रस्य नायकः, लेखस्य पत्रस्य लेखकः, पुस्तकस्य लेखकः इत्यादिकं पुनः सर्वासु विभक्तिषु अस्य उपयोगः कर्तुं शक्यः। कालिदासः रघुवंशस्य कर्ता कारकः कारकः अस्ति। रघुवंशस्य कारकः कालिदासः इति। पुनः वीर सावरकरः राष्ट्रस्य नायकः आसीत् खलु। वीर सावरकर इति भारतमध्ये आगतः नाम भारते निर्मितं, द्रष्टव्यः सः।
अस्तु, एवमेव अस्य उपयोगः। द्रष्टुं दर्शकः गच्छति इति वक्तुं शक्यते। कथं? तुमुन् प्रत्ययस्य यथा क्रियार्थायां क्रिया इति उच्यते खलु, एकां क्रियां कर्तुम् अपरा क्रिया, यथा स्नातुं नदीं गच्छति इति उच्यते खलु, तद्वदेव अत्रापि विद्यालयं गच्छति, पठितुं विद्यालयं गच्छति, पाठकः विद्यालयं गच्छति अथवा शिक्षकः विद्यालयं गच्छति इति अपि वक्तुं शक्यते। शिक्षकः नाम किं? शिक्षयितुम्, अथवा पाठकः नाम किं? पाठयितुं विद्यालयं गच्छति। तद्वत् अत्रापि क्रियार्थायां क्रियां प्रदर्शयितुम् अयं प्रत्ययः उपयोक्तुं शक्यते, नुय् प्रत्ययः। एतत् जातं। ल्यूट प्रत्यय में से ये वुल प्रत्यय बना सकते हैं? हाँ, कैन वी मेक like my I have a sentence here, अहम श्लोकस्य स्मरणं करिष्यामि. Is it ल्यूट प्रत्यय? स्मरणं करिष्यामि, स्मरणं, स्मरणं is ल्यूट प्रत्ययान्त form. हाँ हाँ, is a ल्यूट प्रत्यय, right? हाँ. Can we transfer the same sentence? Can I write it down in this pratyay, वुल प्रत्यय? न न न, ल्यूट् प्रत्ययस्य उपयोगः तत्र ल्यूट् प्रत्यय भाववाचकः, अयं प्रत्ययः कर्तरि कर्तृवाचकः भवति। ओके, तावद् भेदः। स्मरणं भवति, स्मरणं करोति इति भिन्नम्। अत्र तु डायरेक्ट् सब्जेक्ट् एव निर्मीयते खलु अनेन, कारकः, वन हू इज अ परफॉर्मर, राइट? सो सब्जेक्ट इज डिफरेंट, भाव इज डिफरेंट। ओके ओके okay, so this is clear, and along with all the dhatus you can make this kind of forms by using nu pratyaya on that ukarasya sthane tatra ak adesho कृत्वा तत्र रूपं निर्मातुं शक्यते। किंचित् तत्र धातु मध्ये गुण इत्यादिकं भूत्वा यत् कार्यम् आर्धधातुक प्रत्ययपरे यत् कार्यं भवति तत् कार्यं कृत्वा रूपं निर्मातुं शक्यते। अग्रिमः प्रत्ययः वर्तते तृच् प्रत्ययः। तृच् प्रत्ययः समानमेव, यथा अस्माभिः नुल् प्रत्ययः कर्तर्थे निर्मीयते, अयमपि तद्वदेव, सेम सूत्रं, नुल् तृचौ, सेम उदाहरणं, नुल् तृचौ। अधुना नुल् प्रत्ययस्य विषये चिन्तनं न करिष्यते, तृच् प्रत्यय विषये चिन्तनं करिष्यते। धातोः तृच् प्रत्ययः स्यात् इति किञ्चित् सूत्रार्थं संक्षेपेण वदामि। धातोः डुक्रे धातोः तृच् प्रत्ययः स्यात्। कस्मिन् अर्थे? कर्तरि अर्थे। नुल् प्रत्यय अपि तृच् प्रत्यय अपि अर्थः समानमेव, उपयोगः समानमेव। कारकः उपयुज्यते चेदपि उचितं, कर्ता उपयुज्यते चेदपि साधु एव। कथं प्रक्रिया? कृ इति धातु डुक्रे करणे इत्यतः अवशिष्यते कृ। कृ इति धातोः तृच् प्रत्ययः कृतः। तृच् प्रत्ययस्य चकारस्य लोपः भवति। चकारस्य लोपः भवति वाक्येन हलन्त्यम् इत्यनेन इत् संज्ञा, तस्य लोपः इत्यनेन तस्य लोपः भवति, अवशिष्यते केवलं तृ। अत्र अस्मिन् तृ एव अवशिष्यते इति लिखामि। इति अवशिष्यते, तृ कृ तृ इति अवशिष्यते। पुनः अयं तृ प्रत्ययः आर्धधातुकः वर्तते। आर्धधातुकत्वात् आर्धधातुकस्य वलादेः इत्यनेन गुण प्राप्नोति, किन्तु एकाच उपदेशे अनुदात्तात्। यदि धातुः एकाच वर्तते, एकः एव स्वरः धातु मध्ये यदि वर्तते चेत् तस्य इडागमस्य निषेधः भवति। ततः सार्वधातुक आर्धधातुकयोः इत्यनेन इगन्त अङ्गस्य गुणः भवति। नाम इगन्त नाम किम्? इ ऊरु इत्यस्य गुणः भवति। कृ इत्यत्र विद्यमानः यः ऋ तस्य सार्वधातुक आर्धधातुकयोः अनेन सूत्रेण गुणः भवति। गुणो भूत्वा ऋ इत्यस्य गुणः भवति अर्। ततः कर् प्लस् तृ इति स्थितिः वर्तते, कर्तृ इति रूपं भवति। कर्तृ इति प्रातिपदिकं, तस्य रूपं त्रिविधं भवति, पुल्लिङ्गे अपि स्त्रीलिङ्गे अपि नपुंसकलिङ्गे अपि भवति। पुल्लिङ्गे कथं?
कर्ता, कर्तारौ, कर्तारः। स्त्रीलिंगे कर्त्री इति रूपं भवति। नपुंसकलिंगे अपि रूपं भवति, कर्तृ, कर्तॄणि, कर्तॄणि इति रूपं भवति, न उपयुज्यते बहुवारं। पुल्लिंगे एव अथवा स्त्रीलिंगे एव अधिकः उपयोगः। उदाहरणं किं? कार्यस्य कर्ता देव। कर्तृ, एक्सक्यूज मी, कर्तृ किसकी तरफ फॉलो करेगा? नदी, नदी नद्यौ नद्यः, नदी नद्यौ। तो कार्यस्य कर्ता देवदत्तः गच्छति इति वक्तुं शक्यते। कार्यस्य कारकः देवदत्तः गच्छति। अधुना नुल् तथा तृच् उभयम् उदाहरणम् अत्र एव मया प्रदर्श्यते। द्वितीया मध्ये अपि तस्य उपयोगः कर्तुं शक्यते। त्वं कार्यस्य कर्तारम् आह्वय, यू कॉल द परफॉर्मर ऑफ एक्शन, you call to the performer. Or rather than using kartaram given, we can use karakam. Tvam karyasya karakam ahvaya, you call the same performer of action, right? तो ये जहां जहां आप कर्ता, रक्षिता वगैरह वगैरह, गंता, ऐसे जो तृच प्रत्यंत रूप मिलते हैं ना, उनके स्थान पर हम निम्न प्रत्यय करके कारक, गमक, अध्यापक, पाठक ऐसे रूप भी हम कर सकते हैं। ओके, यस, सो बेसिकली here I have put some trich pratyanta rupam. There are many, along with all the dhatus we can add trich pratyanta rupam or nul pratyanta rupam. But this is just for example. You can practice, you can find many more examples like that. Harati, harati iti harta. Harta. Like Krishna gopikasya vastram harta. गोपिकायाः अथवा गोपिकानां दुःखस्य गोपिकायाः उपयोगं कुर्मः। किमर्थं? वस्त्रस्य, वस्त्राणि, वस्त्राणां हर्तारं हर्ता अस्ति। अथवा गोपिकानां दुःखस्य हारकः कृष्णः कुत्र गच्छति? मथुरां गच्छति। गंता। In that Gita, that word is coming Bharta, Bhokta, Maheshwaraha. भर्ता भृ धारण पोषणयोः उपद्रष्टा अनुमन, like a upadrashta anumanta Bharta, Bhokta, Maheshwaraha, right? सेम त्रिच प्रत्यंत रूपम। श्रोता अथवा ज्ञाता, दाता, क्रियता, क्रीणाति, रचयिता, गणयिता, गणिता, गणयिता, चोरयिता. This is how the words will be formed. Okay. I will try to make it. एतेषां वाक्यानामपि उपयोगः कर्तव्यः। एतेषां प्रत्ययानां वाक्येषु उपयोगः कर्तव्यः। तत्र गीतामध्ये बहुवारं एतादृक् रूपाणि आगमिष्यन्ति। अग्रिमः प्रत्ययम् अहं समापयामि कृदन्त प्रत्ययं। ल्यु इति एकः अपरः प्रत्ययः। तत्र नन्दिग्रहि पचादिभ्यो लिन्यचः इति नन्दी नन्द्यादि एकः कश्चन गणः वर्तते। ग्रहि इति ग्रहि इति कश्चन गणः, पुनः पचादि कश्चन गणः। क्रमेण नन्दादि गणः, गृह्यादि गणः तथा पचादि गणः त्रयः गणत्रयम् अस्ति। गणत्रयेभ्यः प्रत्ययत्रयं क्रमेण भवति। कथम्? उदाहरणस्य अर्थः अस्ति नन्द्यादेः
ल्यु प्रत्ययः भवति, ल्युः इति प्रत्ययः। ग्रह्यादेः निनि प्रत्ययः भवति, पचादेः अच् प्रत्ययः भवति। अधुना प्रत्ययत्रयम् उक्तम्, एकम् एकं प्रत्ययं पूर्वं पश्यामः। प्रथमः गणः कः? नन्द्यादिगणः। नन्द्यादिगणे पठिताः ये शब्दाः तेभ्यः शब्देभ्यः किं भवति? ल्यूः प्रत्ययः भवति, ल्यूः इति प्रत्ययः। ओके, ल्यू प्रत्ययेन निर्मितं रूपं भवति। अधुना एतत् सर्वं यत् किञ्चित् किं ग्रीन् कृतं वर्तते, स्लैड् ग्रीन्, तत् अग्रिमे स्लैड् मध्ये प्रदर्शयामि। अधुना नन्द्यादेः ल्युट् प्रत्ययेन रूपं किं भवति? नन्दयति इति नन्दनः, जनयति जनम् अर्दयति इति जनार्दन, लावयति इति लवणः इति रूपं कथं निर्मीयते तस्मिन् विषये किञ्चित् पश्यामः। नन्द्यादिगणस्थः अयं धातु वर्तते, पुनभि इति धातु वर्तते। कस्मिन् अर्थे? समृद्धौ इत्यस्मिन् अर्थे अयं धातुः वर्तते। तत्र पु इत्यस्य रूपं, पु इत्यस्य लोपः भवति बाय आदिरि तुडवः। नदी इत्यत्र विद्यमानः यः इ स्वरः तस्यापि इत् संज्ञा भवति बाय उपदेशे अच् अनुनासिक इत्, अवशिष्यते नद, नद इति अवशिष्यते। अस्तु, ततः नद इत्यस्मात् नन्दनः इति रूपं साधनीयं। कथं साध्यते? उच्यते नन्द्यादेः ल्यु इति कृत्वा। अधुना स्थितिः एवं वर्तते, इदितो धातोः नुम् आदेशः भवति, नुम् इति भूत्वा नन्द इति रूपं भवति, नन्द। ततः तस्य निजन्तरूपं क्रियते, तेन निजन्तकृते तत्र हेतुमति च इति सूत्रेण निच् नाम इकारः तत्र आनीयते, नन्दी इति रूपं भवति। नन्दी इत्यत्र अयं प्रत्ययः भवति ल्यु, ल्युट् प्रत्ययः भवति। ल्यु ल्यूः इति प्रत्ययः, ल्युट् इति न, ल्यूः इति प्रत्ययः। तस्य ल्यु इत्यत्र लकारस्य लशक्व तद्धिति इत्यनेन संज्ञा अवशिष्यते किं? यु इति अवशिष्यते। तत्र यु इत्यस्य स्थाने अस्माभिः पूर्वमेव दृष्टं, यु यत्र वर्तते तत्र युवोरणाकौ इत्यनेन यु इत्यस्य स्थाने अन, उ इत्यस्य स्थाने अक इति भवति। अत्र यु इति आसीत् इति कृत्वा यु इत्यस्य स्थाने अधुना अन इति आदेशः भवति। अधुना नन्दी प्लस अन इति स्थितिः वर्तते। ततः नेरनिरि इति एकं सूत्रं, तत्र निजन्तरूपं यद् भवति, इकारः यत्र आयाति तस्य इकारस्य लोपः भवति, अवशिष्यते नन्द प्लस अन, नन्द प्लस अन। अकारः दकार मध्ये इति प्रातिपदिकं भवति, पुल्लिङ्गे नन्दनः इति रूपं भवति। नन्दनः नाम किम्? आनन्दित करणारा, one who makes happy to their parents, for all the society and the country, etc. So Nandanah, okay, Nandanah, one who makes happy. Nandanah, Nandanam, Nandanaha ityadikam rupam. In that's like a Bhajai Vrajayka Nandanam Samasta Papa Khandanam Svabhakta Chittaranjanam Sadaiva Nandanandanam. तत्र अस्य प्रत्ययस्य रूपं वर्तते। Right? In Krishnastakam, right? Okay. भजे व्रज एकनन्दनं, व्रजस्य एकः एव नन्दनः, व्रजस्य कृते नन्दन आनन्ददाता कः? एकः कृष्णः। तम् अहं नन्दनं भजे, तम नन्दनं, तब व्रज एकनन्दनं, व्रजस्य एकनन्दनं कृष्णम् अहं भजे। समस्त पाप खण्डनं, खण्डनं खण्डयति इति खण्डनः, पापं खण्डयति इति पापखण्डनः, तं पापखण्डनम् अहं भजे, समस्त पापखण्डनम् अहं भजे। This is how the meaning you can get now. Okay. So Khandanam is lut pratyay. Lut pratyay. Huh? And Nandanam is lyu pratyay.
खंडनम ऑल्सो ल्यू प्रत्यय, मंदना Okay, also loop. basically you have to focus on whether that is karta or bhavavachaka. So here one who Okay, got it. khandanam Mhm. of papam, so Yeah, it's a karta, he yeah. becoming karta. So even though it is Okay. pratyay and lu pratyay both look same, Oh, got it, got it, but got it. yeah. Okay, next. नन्द्यादेर् अग्रिमः धातुः सेम् ल्यू प्रत्यय एव भवति, नन्दादिगणे अयं धातुः पठ्यते, अर्ध हिंसायाम् इति धातुः पठ्यते। हा, जन प्लस अर्धि। अधुना जनार्दन इति रूपं कथं साध्यते? अर्ध हिंसायाम्, वन हु किल्स, वन हु डज हिंसा इज कॉल्ड अर्दन। जनम अर्दयति इति रूपं साधनीयं। कथं भवति पश्यामः। अर्ध इति धातोः हेतुमति च इत्यनेन निच् प्रत्ययः भवति, निच् प्रत्ययस्य इकारः अवशिष्यते, अर्धि इति रूपं भवति। ततः अर्धि इत्यस्मात् नन्दिग्रहि प्रचादिभ्यो लिङ् इत्यनेन ल्यूः इति प्रत्ययः भवति। अर्धि प्लस यु, यु प्रत्ययस्य यु अवशिष्यते। ततः किं क्रियते? यु इत्यस्य स्थाने युवोरणाकौ इत्यनेन अन् प्रत्ययः क्रियते, अवशिष्यते अर्ध प्लस अन, अर्ध प्लस अन। ततः रूपं भवति अर्दन। अर्दन। तो जनम अर्दयति, नाशयति, मोक्ष प्रदानेन भक्तस्य इति जनार्दनः हरिः, अथवा जनम नाम लोकम, अथवा जन्म इति अपि शक्यते। जन्म अर्दयति नाशयति, वन हू डायरेक्टली रिमूव्स जन्म, द बर्थ, द will of birth and death, one who destroys that is called janardana. जनार्दनः हरिः, जनार्दनः इति रूपं भवेत् अत्र। हरिः। तथैव तृतीयं रूपं लवणः इति शब्दः भवति। कथं भवति? लुञ् छेदने इति धातुः वर्तते। तस्मात् धातोः नन्दी नन्द्यादिगणे अयं धातुः आयाति इति कृत्वा तत्र यु प्रत्ययः भवति। यु प्रत्ययस्य पुनः लकारस्य संज्ञा भवति, दशक्व तद्धिते यु इति अवशिष्यते। ततः लु प्लस यु इति स्थितिः सार्वधातुकार्धधातुकयोः इत्यनेन तस्य किं भवति? लु इत्यत्र विद्यमानः यः उकारः तस्य गुणः कर्तव्यः, लो इति भवति। ततः यु इत्यस्य स्थाने युवोरणाकौ इत्यनेन सूत्रेण अण प्रत्ययः भवति। लो प्लस अन इति स्थितिः वर्तते। ततः अयादि आदेशः लवणः इति रूपं भवेत्। वस्तुतः रूपं कीदृशं भवेत्? रूपम् एवं भवेत्, लवण इति भवति खलु, अण् प्रत्यय क्रियते तथा भवेत्। किन्तु अत्र नकारत्वम् आनेतुं तत्र रकार अपि नास्ति, ऋकार अपि नास्ति, शकारः अपि नास्ति चेत् लवणः इति कथम् अभूत्? तत्र उच्यते निपातनम् अत्र क्रियते। निपातनं क्रियते नाम तस्य कृते किमपि सूत्रं नास्ति, तत्र पाणिनिना यथा लिखितं तथैव अस्माभिः वक्तव्यम् इति अर्थः। लवणः इति कदापि साधु न, लवणः नकार मूर्धन्य नकारः सहितं रूपम् एव साधुरूपम् इति निपातनेन अस्माभिः ज्ञायते। लवणः, लवण मीन्स् साल्ट्। अस्तु, अधुना नन्द्यादिगणे विद्यमानानि So you mean लवन पाणिनि जी ने बनाया ही नहीं है, इसीलिए लवणः ही प्रचलित है, ऐसी बात है? ना, वो बोलते हैं इसके लिए कुछ प्रक्रिया नहीं है, डायरेक्टली लवणः ऐसा ही बोलना है। ओके। हाँ, इस शब्द को लवण दंत्य नकार न बोलते हुए डायरेक्टली हम लवणः ऐसा ही बोलेंगे, मूर्धन्य नकारांतर रूप ही बोलेंगे। यदि कोई पूछता है वहां अण प्रत्यय होता है तो अण प्रत्यय की जगह पे दंत्य नकार है, आपने मूर्धन्य नकार कैसे लाया? तो उसके लिए हाँ, सूत्र नहीं है, हाँ, उन्होंने बोल दिया ऐसा करना है तो हम ऐसा करेंगे। उसको निपातन बोलते हैं।
तो हमने अभी कौन से प्रत्यय देखे? लू प्रत्यय के 3 एग्जाम्पल्स देखे। पहला एग्जाम्पल था नंद, नंदी गण में पठित अयम नंद धातु। दूसरा धातु था अर्ध, अर्ध अर्ध धातु था, जनार्दन उसका रूप देखा। तीसरा रूप देखा लुई छेदनी इसका। हाँ, तो नंद गण में अभी इस सूत्र में से हमने कितना कवर किया? सिर्फ इतना पार्ट हमने कवर किया। नंदी गण में जो विद्यमान धातु है उन धातुओं से ल्यू प्रत्यय होता है। ठीक है, अभी उस सूत्र का दूसरा पार्ट है ग्रही, और उससे क्या आदेश होगा? निनि, निनि ऐसा प्रत्यय होगा। ग्रही धातु में, गण में विद्यमान जितने भी धातु है उन धातु से निनि प्रत्यय होगा। अभी अगला प्रत्यय वो देखेंगे हम। निनि प्रत्यय है, निनि का बचता क्या है? इन बचता है उसका। हाँ, तो उसमें कुछ एक, अभी सूत्र वही सूत्र है, थोड़ा सा मैंने ये कलर चेंज कर दिया। अभी हमारा फोकस इसके ऊपर है। ग्रह्यादेर निनि, उसका क्या क्या बचता है? ग्राही, स्थायी, मंत्री आदि रूप उससे बनाते। तो ग्रह उपादानी ऐसा धातु है। ग्रह धातुभ्यः निनि प्रत्यय भवति। बाय नंदिग्रही पचादिभ्यो लुनिञ्चः तेन निनि प्रत्यय भवति। अवशिष्यते किम्? इन् प्रत्यय अवशिष्यते। गत स्लाइड मध्ये मया किञ्चित् चेंज कर्तव्यम् अत्र। नकार हलन्त्य भवेत्। हाँ, इन् प्रत्यय भवति। इकारस्य संज्ञा उपदेशे अच अनुनासिक इत्यनेन तस्य नकारस्य अपि संज्ञा अवशिष्यते केवलम् इन् प्रत्यय। अस्तु, ततः अत उपधायाः, उपधा मध्ये यदि अकारः वर्तते, उपान्त्य अकारः यदि विद्यते चेत् तस्य किं भवति? दीर्घः भवति चेत् ग्रह इत्यस्य ग्राह प्लस इन् इति रूपम् अभूत्। केन? अत उपधायाः इत्यनेन। ततः ग्राहीम् इत्यस्मात् प्रातिपदिकात् सुप्रत्ययः आनीयते। सुप्रत्ययः यदा भवति सौ च इत्यनेन तत्र उपधायः वर्तते अधुना हि, तस्य दीर्घः भवति। ग्राहीन् इति रूपम् अभूत्। ग्राहीन् प्लस सु, ततः सुप्रत्ययस्य लोपः भवति। हलङ्ग्याभ्यो दीर्घाश्रुतिस्य प्रोक्तं हल् लुप्यते। तत् किम् अवशिष्यते? ग्राहीन् इति अवशिष्यते। नकारस्यापि लोपः भवति। न लोप प्रातिपदिकान्तस्य अवशिष्यते ग्राही इति रूपम्। ग्राही नाम किं? गृह्णाति इति ग्राही, वन हू ग्रास, ग्राही। स्थायी, तिष्ठति इति स्थायी, वन हू स्टेज इज कॉल्ड स्थायी। मंत्री नाम किं? मंत्रयते इति मंत्री, वन हू डज मंत्रणा, उपदेश इत्यादिकम्। तत् कथं भवति? गति निवृत्तौ तिष्ठति इति स्थायी खलु। तस्मात् स्था धातोः निनि प्रत्ययः इन् अवशिष्यते। आतो युक् इत्यनेन चिन् कृतोः य इति तत्र आनीयते। स्थाय इति रूपं भवति। स्थाय प्लस इन् रूपं भवति स्थायिन्। सुप्रत्ययः ततः सौच इत्यनेन सूत्रेण स्थायी, तत्र यकार उत्तरी यः इ वर्तते सः दीर्घः भवति। स्थायीन् इति रूपं भवति। सुप्रत्ययस्य लोपः अलङ्गाभ्यो दीर्घस्तुतिस्य प्रक्तं हल् लुप्यते। ततः नकारस्य अपि न लोप प्रातिपदिकान्तस्य इत्यनेन लोपः अवशिष्यते। स्थायी नाम तिष्ठति इति स्थायी, वन हू स्टेज। तत्वद् मंत्री इति रूपं साधनीयं। कथं? मंत्री गुप्तभाषणे इति धातु वर्तते। ततः नुमागमः इति धातोः इत्यनेन नुमागमः मंत्री इति रूपं भवति। सत्यापपाश वीणा इत्यादि बृहत् सूत्रं वर्तते, तत् न लिखितमत्र। मंत्रीन्, ततः सर्वं प्रक्रिया समानमेव। मंत्री इति रूपम् अनेन अपि साध्यते। ततः अच् इति सूत्रस्य तृतीयः भागः अधुना द्रष्टव्यः। अस्माभिः नन्दी इति दृष्टं, ग्रही इति दृष्टम्। अधुना तृतीयगणः आसीत् पचादिगणः। ओके, पचादिगणे कः आदेशः भवति? नन्द्यादिगणे ल्यु इति आदेशः भवति। ग्रही इत्यादिगणे निनि इति आदेशः भवति। पचादिगणे इत्यत्र अच् इति आदेशः भवति। पचादेश अत्र अधुना कर्तव्यम्। अयम् आकृतिगणः। अधुना डुपचष् पाके इति मूलरूट्, तत्र पच् इति अवशिष्यते। लु इत्यस्य संज्ञा
अकारस्य उपदेशः च अनुनासिक इत्यनेन षकारस्य हलन्तम् इत्यनेन संज्ञा केवलम् अवशिष्यते पच्। तस्मात् पच इति धातोः नन्दिग्रहि पचादिभ्यो लुण्यचः इत्यनेन अच् प्रत्ययः भवति। अच् इत्यत्र अकारः अवशिष्यते, चकारस्य पुनः इत् संज्ञा अस्ति। अधुना सः अकारः कुत्र चकार मध्ये गच्छति, रूपं भविष्यति पचति इति पचः। पचति। पाचकः अल्सो, पचकः पचः अल्सो, सूदः इत्यपि अर्थः। चलति इति चलः, one who wanders is called one who walks is called chalah. Patati, patati iti patah, divyati iti devah, chorayati iti chorah. चोरः। एवमेव सर्वाण्यपि रूपाणि अत्र भविष्यन्ति। अत्र पचादिगण गणमध्ये एवं पतः, देवः, चोरः, गणः इत्यादिकं रूपम् आकृतिगणः वर्तते। आकृतिगणः नाम यदि एवं रूपाणि दृश्यन्ते चेत् ज्ञातव्यम् अयं पचादिगण मध्ये आयाति। तो हम जितना तो बना सकते हैं, इनको समझ लेना है कि ये पचादिगण में आ जाते हैं। ठीक है, आज इतने मतलब प्रत्यय सफिशिएंट है। हमने कौन कौन से प्रत्यय देखे? हमने लू प्रत्यय देखा, उसके बाद त्रिच प्रत्यय देखा, नी प्रत्यय देखा, नीनी प्रत्यय देखा और अच प्रत्यय देखा। 5 प्रत्यय लगभग हमने देखे। ओके, आज इतना सफिशिएंट। I will make the sentence next time. पूर्णमदः ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। शांति शांति।